ॐ गायत्री देव्यै नमः। अथ गायत्री कवचम्। विनियोगः। ॐ अस्य श्री गायत्री कवचस्य ब्रह्मा ऋषि गायत्री छन्दो गायत्री देवता। ॐ भूबीजं भुवः शक्तिः स्वः कीलकं गायत्री प्रीत्यर्थं जपे विनियोगः। ध्यानं पञ्चवक्त्रां दशभुजां सूर्यकोटिसमप्रभां सावित्रीं ब्रह्मवरदां चन्द्रकोटिसुशीलतां त्रिनेत्रां शितवक्त्रां च मुक्ताहारविराजितां वराभयाङ्कुशकशाहेम पात्राक्षमालिकां शङ्खचक्राब्जयुगलं कराभ्यां ददतीं वरां शितपङ्कजसस्थां च हंसारूढां सुखस्थितां ध्यात्वेवं मानसाम्भोजे गायत्री कवचं जपेत्। ॐ ब्रह्मोवाच। विश्वामित्रमहाप्राज्ञ गायत्री कवचं शृणु। यस्य विज्ञानमात्रेण त्रैलोक्यं वसयेत् सावित्री मे शिरः पातु श्रिखायाममृतेश्वरी। ललाटं ब्रह्मदेवत्या भ्रुवो मे पातु वैष्णवी। कर्णो मे पातु रुद्राणी सूर्या सावित्रिकाम्बिके। गायत्री वदनं पातु शारदा दशनच्छदो। द्विजान्यज्ञप्रिया पातु रसनायां सरस्वती। सांख्यायनी नासिका मे कपोलो चन्द्रहासिनी। चिबुकं वेदगर्भा च कण्ठं पात्वाघनाशिनी। स्तनो मे पातु इन्द्राणी हृदयं ब्रह्मवादिनी। उदरं विश्वभोकत्री च नाभो पातु सुरप्रिया। जङ्घनं नारसिंही च पृष्ठं ब्रह्माण्डधारिणी। पार्श्वो मे पादु पद्माक्षी गुह्यं गोगोत्रिकावतु। ऊर्वोरोङ्काररूपा च जानुवो सन्ध्याम्बिकावतु। जङ्घयो पातु अक्षोभ्या गुल्फयोर्ब्रह्मेर्षिका। सूर्या पद्वयं पातु चन्द्रा पादाङ्गुलीषु च। सर्वाङ्गं वेदजननी पातु मे सर्वदा नघा। इत्येतत् कवचं ब्रह्मान् गायत्र्या सर्वपावनम्। पुण्यं पवित्रं पापघ्नं सर्वरोगनिवारणं। त्रिसन्ध्याय पठेद्विद्वान् सर्वान् कामानुवाप्नुयात्। सर्वशास्त्रार्थतत्त्वज्ञः स भवेद्वेदवित्तमः। सर्वयज्ञफलं प्राप्य ब्रह्मान्ते समवाप्नुयात्। प्राप्नोति जपमात्रेण पुरुषार्थश्च चतुर्विधः। श्री विश्वामित्रः सहितोक्तं गायत्री कवचं सम्पूर्णम्।